Namaste devotees. Today we are listening to Vishwaroopa Mantra. By listening to this mantra, results of listening to mantras of all gods will be obtained and enormous punya phala will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा। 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 न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा। नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा। नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा।